This conference will now be recorded. अथ शब्दानुशासनम् अथ माहेश्वराणि सूत्राणि अ इ उन ऋलृक् ए ओङ् ऐ छय वरट् लण् यमगणनं जभै घडदश जबगडदश खप चटत चटतौ कपै शसर्हल् इति माहेश्वराणि सूत्राणि अथ अष्टाध्यायी सूत्रपाठः पञ्चमोऽध्यायः द्वितीयः पादः। सुमति भगिनी महोदय अद्य वक्तु धान्यानां भवने क्षेत्रे खै धान्यानां भवने क्षेत्रे खै धान्यानां भवने क्षेत्रे खै व्रीहिशाल्योर्ढक् व्रीहिशाल्योढक व्रीहिशाल्योढक यवयवकषष्टिकादत् यवयवकषष्टिकाद्यत् यवयवकषष्टिकाद्यत् विभाषातिलमाशोमा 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 भङ्गाणुभ्यः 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 सर्वचर्मणः कृतः सर्वचर्मणः कृतः सर्वचर्मणः कृतः खखयो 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 यथा मुखसम्मुखस्य यथा मुखसम्मुखस्य यथा मुखसम्मुखस्य दर्शनः खः दर्शनखः दर्शनखः तत्सर्वादेः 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 पथ्यङ्गकर्मपत्रपात्रम् पथ्यङ्ककर्मपत्रपात्रम् पथ्यङ्गकर्मपत्रपात्रम् व्याप्नोति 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 आप्रप्रदम् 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 प्राप्नोति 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 अनुपदसर्वान्नायानयम् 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 बद्धा भक्षयति नेयेषु बद्धा भक्षयति नेयेषु बद्धा भक्षयति नेयेषु परोवरपरम्पर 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 पुत्रपौत्रमनुभवति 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 अवारपारात्यन्त अवारपाराद्यन्त अवारपारात्यन्त अनुकामं गामी अनुकामं गामी अनुकामं गामी समां समां विजायते समां समां विजायते समां समां विजायते अद्यश्वीनावष्टब्धे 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 आगवीनः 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 अनुग्वल्लङ्गामी अनुग्वलङ्गामी अनुग्वलङ्गामी अध्वनो यत्खौ अध्वनो यत्खौ अध्वनो यत्खौ अभ्यमित्राच्छच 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 गोष्ठात् खै भूतपूर्वे गोष्ठात् खै भूतपूर्वे गोष्ठात् खै भूतपूर्वे अश्वस्यैकाः गमः अश्वस्यैकाः गमः अश्वस्यैकाः गमः शालीनकौपीने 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 अधृष्टपूर्वे
अधृष्टाकार्ययोः अधृष्टाकार्ययोः व्रातेन जीवति व्रातेन जीवति साप्तपदीनं सख्यम् साप्तपदीनं सख्यम् हय्यङ्गवीनं संज्ञायाम् हय्यङ्गवीनं संज्ञायाम् तस्य पाकमूले पील्वादिकर्णादिभ्यः कुणब्जाहचौ पक्षातिः तेन वित्तश्चुञ्चुप्चणपौ विनैभ्यां नानायो न सह वेश्शालच्छङ्कटचौ सम्प्रोदश्च कटच अवात्कुटारच्च न ते नासिकायाः टिटैनाटच भ्राटचः क्षन्तव्याय महोदय संज्ञायामस्ति संज्ञायां त्यक्तवान् वा अहं संज्ञायां टिटैनाटच भ्राटचः अस्ति महोदय भ्रटचः वा भ्राटचः वा पुस्तके तु भ्रटचः अस्ति अस्तु भ्रटचः तत् वेब्सैट् मध्ये भ्राटचः अस्ति अहमेकवारं पश्यामि भ्रटचः अस्ति महोदय भ्रटचः इत्येव वरम् इत्येव भ्रटचः सो भ्रटचः सो वी हैव टु करेक्ट भ्रटचः एतद् समीकुर्मः पुनः वदामि न ते नासिकायाः संज्ञायां टीटैनाटच भ्रटचः नेर्बिडच बिरीसचौ नेर्बिडच बिरीसचौ इनच पिटच चिकिचिचा चिकचिचा बालानां कृते बहु आनन्ददायकं भवति उपाधिभ्यां त्यकन्नासन्नारूढयोः कर्मणि घटोठच तदस्य संजातं तारकादिभ्य इतच प्रमाणे द्वयसच दघ्नैमात्रचः पुरुषहस्तिभ्यामञ्च
पुरुषहस्तेभ्याम् अञ्च यत्तदेतेभ्यः यत्तदेतेभ्यः परिमाणे वतुप् परिमाणे वतुप् किमिदम्भ्यां वोघः किमः संख्यापरिमाणे दति च किमः संख्यापरिमाणे डति च Namaskar, sir. I checked the PDF file I have. It has Bratachaha. I don't know. Maybe it's a Paryaya Pada. I don't know. Verse 32. Remember, we said it's a Bratachaha. It is my downloaded form. I have Bratachaha. Now I have to check the other commentaries, but right now, so don't know whether it's wrong or right. अत्र तु भ्रटच एव काशिकायामपि सिद्धान्तकौमुद्यामपि तदा Bratachete Pratyaya. Bratach is a Pratyaya. Yeah. Bratachaha Potraga. तत्र भ्रटच् इति प्रयोगः असाधुः चिन्तनीयम् इति नीलेश महोदयेन स्थापितं कथं स्थापितम् इति पृष्ट्वा तद् वदामि अहं एतत् सूत्रस्य परिशीलनं कृत्वा निर्णयं करोमि अस्तु धन्यवादः इदानीम् एके अपि वक्तुम् इच्छन्ति कृपया विहान् अंड् प्रगुण वदतु किं वक्तुम् इच्छति Sir, अहं 26 to तृतीयाध्यायस्य द्वितीयपदे 26 to 80 वदामि वदतु फलेर्ग्रहिरात्मं भरिश्च छन्दसि वनजनलक्ष्मीमथाम् एजे खश नासिकास्तनयोर्ध्माधेटोः नाडीमुष्ट्योश्च उदिकूलेरुदिबहोः वहाभ्लेलिहः परिमाणे पचः मितनके च विध्वरुषोस्तुतः असूर्यललाटयोर्दृशितपोः उग्रं पश्येरं मदमाणिन्धमाश्च प्रियवशेवदः खच उग्रं पश्ये पुनः वदतु उग्रं पश्येरं मदपाणिन्धमाश्च प्रियवशेवदः खच सम्यक् गच्छतु करयोस्तापेः वाजियमोव्रते पूः सर्वयोर्दादिसहोः सर्वकूलाभ्यकरीष्येषु कषः मेघत्तिभयेषु क्रियः क्षेमप्रियमद्रेण च आशिते भुवः करणभावयोः संज्ञायां भृतृभृजिधारिसहितपितमः गमश्च अन्ताद्यन्ताद्वधूरपार सर्वानन्तेषुडः आशिषिहनः अपे क्लेशतमसोः कुमारशीर्षयोर्निनिः लक्षणे जायापत्योष्टक अमनुष्यकर्तृके च शक्तौ हस्तिकपाटयोः पाणिकताडकौ शिल्पिनि आढ्यसुभगस्थूलपरिदनग्नान्धप्रियेषु त्वर्थेष्वद्वौ क्रियः करणेऽख्युन् कर्तरि भुवः कृष्णुच्छुकयौ स्पृशोऽनुदके क्विन् ऋत्विक्तृक्स्रग्विकुष्णिकञ्जुयुजिकृञ्चाञ्च त्यदादिषु दृशो नालोचने कञ्च सत्सु द्विषद्रुहदुहयुधभिदभिदच्छिदजिनीराजामुपसर्गे विक्वप भजोन्विः छन्दसि सहः वहश्च काव्यपुरीशपुरीष्येष्ण्यट अव्येनन्तः पादं जनसनकमोविड अदोनन्ने क्रव्ये च दुहः कक्षश्च मन्त्रे श्वेतवहोक्तशस्पुरु मन्त्रे श्वेतवहोत्कथः पुरोडाशो
वहोक्तश पुरोडाशोन्विन् पुरोडाशोन्विन् अग्रे अस्तु 71 पर्यन्तम् उक्तवान् अग्रे अपरस्मिन् दिने वक्तुं शक्यते धन्यवादाः विहान् वदति वा आम् सर् अहं 60 सूत्र वदामि 26 to 60 सर् अस्तु वदतु हले दहिरात्रं छन्दसि वनसनरक्ष्यमथाम् एजे खसे नासिकास्तनयोर्ध्मरेतोः नाडीमुष्ट्योश्च उदिकूलेरुदिवहोः वहाभ्रेयः परिमाणे कचः वितनखे च विध्वर्षोस्तुतः असूर्यललाटयोर्दृशितपोः उग्रं पश्येरम्मतपाणिन्धमाश्च यवशे वदः खच द्विषत्परयोस्तापेः वाच्यमोव्रते कूस्तर्पयोर्दारिसहोः सर्वकूलाभ्रकरीशेषु कषः मेघत्तिभयेषु प्रियः क्षेमप्रियमन्त्रेण च असूर्यललाटयोर्दृशितपोः आशिते भुवः करणभावयोः संज्ञायां हृद्रवृजिधारिसहितपितमः गमश्च अन्तात्यन्ताध्वधूरपाः सर्वानन्देषु आशिषिहनः अपेक्लेशतमसोः कुमारशीर्षयोर्णिनिः लक्षणे जायावत्योस्तक अमनुष्यकर्तृके च चक्तौ हस्तिकपाटयोः पाणिघटाडखौ शिल्पिनि आज्यसुहस्थूलबलितनग्नाञ्च प्रियेष्वच्वौ प्रियः करणेक्षन् कर्तरिभुवः कृष्णस्फुकर्णौ पृशोनुदके क्विन् पृथ्विग्दृक्स्रग्विकुष्णिगञ्जु युजिकृञ्चाञ्च यदादिशु दृशो नालोचने कञ्च धन्यवादाः सर् धन्यवादाः इदानीं कक्षायाः स्थगनं कुर्मः अत्रैव यतोहि अन्ये केऽपि न सन्ति येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तुं तस्मै पाणिनये नमः धन्यवादाः श्वः मिलामः